ईपीजी पाठशाला कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम्। डॉक्टर शत्रुघ्न पाणिग्राही श्री सोमनाथ संस्कृत विश्वविद्यालये वेद विभागे कार्यरतोऽस्मि। भवन्तः जानन्ति वेदस्य विषये वेदः भवत्येव त्रिकालबाध्यः नित्यः शाश्वतः परमात्मनः निःश्वासभूतोऽयं वेदः अपौरुषेयः विश्वस्य यत् मौलिकं तत्त्वं विद्यते येन अस्य विश्वस्य सृष्टिर्भवति स्थितिर्भवति विनाशश्च भवति तदेव वेदशब्देन आख्यायते। वेदः स्वयं सिद्धः स्वतः प्रमाणं वर्तते। अतः मनुना उक्तं यः कश्चित् कस्यचित् धर्मो मनुना परिकीर्तितः स सर्वविहितो वेदे सर्वज्ञानो मयो हिषः। आचार्य सायणापि स्वकीय भाष्यभूमिकायाम् उक्तम् इष्टप्राप्ति अनिष्टपरिहारयो रलौकिक उपायं जो वेदयति स एव वेदः। अस्य प्रमाणविषये नास्ति कापि शंका। प्रत्यक्षेण अनुमित्या वा यस्तुपायो न विद्यते एनं विन्दति वेदेन तस्माद् वेदस्य वेदता। वेदस्य अर्थः भवति वा ज्ञानं विद्ज्ञाने विद्विच्चारणे विद्सत्तायां विद्युल्लाभे इति वेदः। तेषु चतुर्षु वेदेषु ऋग्वेदस्य स्थानं सर्वोपरि विद्यते। प्राचीनतमः विशालकायः वेदः अस्ति। अस्य मन्त्रस्य माध्यमेन यज्ञकर्मणि देवानाम् आवाहनं भवति। यज्ञकर्मणि आवाहनार्थं होता नामक ऋत्विकी अस्य वेदस्य पाठं करोति। तत्र स्तुतिपरकमन्त्राणाम् एव व्याख्यानं वर्तते। तत्र ऋग्वेदः द्विधा विभज्यते मण्डलक्रमेण अष्टकक्रमेण। तत्र मण्डलक्रमेण 10 मण्डलानि सन्ति, अष्टकक्रमेण अष्टकानि सन्ति। अत्र ऋग्वेदेषु प्रायशः बहूनि सूक्तानि सन्ति। तेषु पर्जन्यसूक्तम् अन्यतमम्। पर्जन्यसूक्तस्य मुख्य प्रतिपाद्य विषयम् अस्ति यत् पर्जन्यदेवः देवत्वेन एव स्तूयते। देवः सः भवति यः अपरेभ्यः किमपि ददाति, यः अपरेभ्यः किमपि प्रयच्छति स एव देवः। अत्रापि पर्जन्यदेवः अस्माकं कृते वृष्टि प्रयच्छति, धनम् अपि प्रयच्छति। वृष्ट्या किं भवति तत्र अन्नानि भवति, अन्नात् प्रजाः जायन्ते। अतः निरुक्तशास्त्रे आचार्य यास्केन प्रोक्तं देवो दानाद्वा द्विपानाद्वा द्योतनाद्वा द्युस्थानो वा भवति। अत्र पर्जन्यसूक्ते सम्पूर्णरूपेण अत्रि ऋषिः पर्जन्यदेवता त्रिष्टुप् छन्दः वर्तते। तत्र ऋषिः कथयति हे पर्जन्यदेव त्वम् अस्माकं कृते सुखकर भव, अस्माकं कृते सुखं देहि, सुखं प्रयच्छत। यतोहि मानवः जीवपुरुषः किं करोति सुखप्राप्त्यर्थं शान्तिप्राप्त्यर्थं मङ्गलकामनार्थम् एव तत्र स्तौति। तदर्थमपि अत्रापि पर्जन्यस्य देवस्य स्तुतिर्भवति। पर्जन्यदेवस्य स्थानं वर्तते एव अन्तरिक्षलोकं। शुक्लयजुर्वेदानुसारं प्रतिलोकम् एव 11 संख्यकाः देवाः सन्ति। प्रतिलोके 11 संख्यकाः देवाः सन्ति। तेषु इन्द्रः, त्रिः, आप्तः, अपानपात्, मातरिश्वा, वायुः, मरुतः, अहिबुध्नः, पर्जन्यः, आपः इत्यादयः अन्तरिक्षस्थानीयः देवाः सन्ति। त्रिषु सूक्तेषु अस्य देवस्य स्तुतिर्दृश्यते। अयं मेघस्य अभिमानी देवते इति मन्यते। सिंह इव गर्जनं कृत्वा पर्जन्यदेवः वृक्षान् राक्षसांश्च निहन्ति। अस्य महावधात् सर्वे बिभ्यति। जलवृष्टिः पर्जन्यस्य मुख्यं कर्म विद्यते। सर्वत्रासौ रेतूनां जलं दधाति, उर्वरतां च जनयति। पुनश्च अनेन वाताः वान्ति, विद्युतश्च विलसन्ति। पर्जन्य अपां वर्षिता गर्जन शब्दं कुर्वन् ओषधीषु गर्भस्थानीयम् उदकं स्थापयति, वृक्षान् विहन्ति, दुष्कृतं हन्ति। पर्जन्यदेवः पृथिवीम् उदकेन अक्ति येन ओषधयः प्रवर्धन्ते विश्वमिदं मोदते च। अतः स्तोता पर्जन्यस्य स्तुतिं कुर्वन् अन्नराशिं भोजनाय प्राप्नोति। पर्जन्य शब्दो यास्केन स्वकीय निरुक्त ग्रन्थे बहुधा प्रतिपादितः। पर्जन्यः तृप्तेः आद्यन्त विपरीतस्य तर्पयिताजन्यः परे जेता वा जनयिता वा पार्जयिता रसानामिति। अर्थात जह जनानां हितसाधनं करोति, जह श्रेष्ठोत्पादक अस्ति, जह रसानां संग्रहं करोति सः पर्जन्यः। जन्यान् प्रुणाति पूर्णान् करोति इति पर्जन्यः। तत्र प्रथममन्त्रः अच्छा वदत् अवसं गीर्भिराभिः स्तुहि पर्जन्यं नमसा विवाश कनेक्रदत् वृषभो जीरदानु रेतो दधाति ओषधीषु गर्भम्। पदपाठः अच्छा वद तवसं गिर्भिः आभिः स्तुहि पर्जन्यं नमसा आ विवाश कनिक्रदत् वृषभः जीरदानुः रेतः दधाति ओषधीषु गर्भम्। अन्वयः तवसं पर्जन्यम् अच्छा वद।
आभिः गिरिभिः स्तुहि नमसा आविवाश वृषभः जीरदानुः कनिक्रदत् ओषधीषु गर्भं रेतः दधाति तवशं नाम बलवन्तं पर्जन्यं नाम मेघम् अच्छा वद पार्थय आभिः एताभिः गिरिभिः नाम वैदिक मंत्रस्तुतिभिः स्तुहि स्तवनं विधेहिति भावः नमसा हविर्लक्षणेन अन्येन नमस्कारेण वा आविवासः समन्तात् परिचर सेवस्व वा वृषभः जलस्य वर्षकः मेघः जीरदानुः इति क्षिप्रमेव फलप्रदः सैव पर्जन्यः कर्णिक्रदत् गर्जन शब्दं कुर्वन् ओषधीषु फलपक्वान्तेषु वनस्पतिषु गर्भं गर्भस्थानीयं रेतः नाम उदकं जलं बीजं वा दधाति स्थापयति। अत्र व्याख्या भवति हे स्तोत त्वं बलवन्तं शक्तिशालिनं पर्जन्यं देवम् अभिलक्ष्य प्रार्थय जतो हि स एव पर्जन्यः पावृट्काले भूयो भूयो गर्जनां कुर्वन् पादपेषु चेतना संस्कारमुत्पाद्य तेषु बीजतत्वरूपेण जलधानं विधत्ते। रेतः नाम जलम् एव जीवोत्पत्तौ एव प्रथम कारणं भवति। अतः जलसंस्कार विहीने क्षेत्रे जीवोपपन्नस्य वैर्थम इति अर्थः। द्वितीयो मंत्रः विवृक्षान् हन्युत हन्ति रक्षसो विश्वं विभाय भुवनस्य महावधात् ऊता नागा ईशते वृष्ण्यावतो जतपर्जन्यस्तनयन् हन्ति दुष्कृतः। पदपाठः विवृक्षान् हन्ति उत हन्ति रक्षसः विश्वं विभाय भुवनं महावधात् उत अनागाः ईशते वृष्ण्यवतः यत् पर्जन्यः स्तनयन् हन्ति दुष्कृतः। अन्वयः वृक्षान् विहन्ति उत रक्षसः हन्ति महावधात् विश्वं भुवनं विभाय यत् पर्जन्यः स्तनयन् दुष्कृतः हन्ति उत अनगाः वृष्ण्यावतः ईशते। पदार्थः सः पर्जन्यः वृक्षान् नाम तरुन् पादपान् वा विहन्ति विहन्ति नाम स्वजलवर्षणेन विशेषरूपेण वृक्षान् उत्पाटयति इति भावः। उत अपि च एवं च रक्षसः नाम राक्षसान् हन्ति निहन्ति मारयन्ति वा महावधात् महाविनाश कारणात् विश्वं समस्तं सर्वं वा भुवनं जगत् भूतजातं विभाय बिभेति जत् जस्मात् पर्जन्यः नाम मेघः स्तनयन् गर्जनां कुर्वन् दुष्कृतः दुष्कर्मकारिणः दुष्टप्राणिनो वा हन्ति मारयति अपसारयति जनेभ्यः पृथक् जलप्लावनैः इति शेषः। तथैव तैः दुष्कृतैः सह उत अपि च ये अनागाः अर्थात् अनपराधः निष्पापोऽपि जनः वृष्ण्यावतः शक्तिमतः पापकर्मकारिणः तेपि ईशते पलायते। अर्थात् अनेन किं भवति जे खलु अनपराधिनः जनाः तेपि भित्त्वा एव पलायनं कुर्वन्ति। संस्कृत व्याख्या भवति अस्यामृति एव पर्जन्यदेवस्य विनाशकरूपत्वं वर्णनं प्रतिपादितमस्ति। अयमेव पर्जन्यदेवः स्वजलितप्लावनैः सर्वान् वृक्षान् धराशायिनः करोति अपि च सर्वाणि रक्षांसि हन्ति महाविनाशात् महाप्रलयाच्चापि सम्पूर्णं जगत् बिभेति। यदा अयं च पर्जन्यः गर्जनं कुर्वन् दुष्टकर्मकारिणो विनाशयति तदा सर्वव्यापके विनाशे दुष्टैः सह सज्जनः अपि विनाशं लभन्त इति न्यायेन अनपराधः निष्पापोऽपि जनः अस्मात् शक्तिमतः वर्षणशीलात् वा पर्जन्यात् भयात् पलायते। रथीव कषयाश्च अभिक्षिपन् दूतान् कृण्वते वर्षम् अह धूरात् सिंहस्य स्तनथा उदीरते जत पर्जन्य कृणते वर्षं नभः। पदपाठः रथि इव कषया अश्वान् अभिक्षिपन् आविः दूतान् कृणुते वर्षान् अह दूरात् सिंहस्य स्तनथः उत ईरते जत पर्जन्यः कृणुते वर्षं नभः। अन्वयः कषया अश्वान् अभिक्षिपन् रथि इव सः अहवर्षान् दूतान् आविः कृणुते यत् पर्जन्यः नभः वर्षं कृणुते तदा सिंहस्य स्तनथः दूरात् उदीरते। कषया रथयुक्तानां ताडिन्या एव कषया नाम ताडिन्या अश्वान् घोटकान् रथान् वा अभिक्षिपन् अभिप्रेरयन् रथि इव सारथि इव रथस्वामी अहः पादपुरण निपातः निश्चयार्थको वा वर्षान् दूतान् वर्षणशीलान् दूतस्थानीयान् मेघान् आविः कृणुते प्रकटयति यत् यदा पर्जन्यः मेघः नभः नाम अंतरिक्षं वर्षं वर्षणशीलं कृणुते करोति तदा सिंहस्य सिंहवत् सिंहस्य इवेति लुप्तोपमा
अवर्षण हेतुना शब्दपितुर्वा मेघस्य स्तनथः स्तनथः नाम गर्जन शब्दः दूरात् विप्रपृष्टात् अंतरिक्षलोकात् भावः उदीरते उद्गच्छन्ति प्रादुर्भवन्ति। अत्र ऋषिः मन्त्रेऽस्मिन् पर्जन्यस्य वृष्टिकर्म गर्जन व्यापारं च वर्णयति। अयं पर्जन्यदेवः वर्ष ऋतौ यथा रथस्वामी रथान् कशाग्रे गमनाय प्रेरयति तथैव मन्ये तत्स्थानीयया विद्युत्कषया पर्जन्याधिष्ठातृदेवोऽपि जलवर्षणशीलान् दूतस्थानीयान् वेगान् आकाशे आविष्करोति। यदा सः पर्जन्यदेवः मेघान् नभस्य आविष्करोति तदा अन्तरिक्षात् वारं वारं सिंहस्यैव गर्जनं श्रूयते। अस्यां रुचि उपमालङ्कारस्य प्रयोगः वर्तते। कषया विद्युता सह अश्वस्य मेघेन सह रथस्वामिनः पर्जन्येन सह तुलना दृश्यते। चतुर्थ मंत्रः प्रवाता वान्ति पतयन्ति विद्युत उदोषधि जिहते पिन्वते स्वः इरा विश्वस्मै भुवनाय जायते जत पर्जन्यः पृथिवीं रेतसावति। पदपाठः प्रवाताः वान्ति पतयन्ति विद्युतः उत ओषधिः जिहते पिन्वते स्व इति स्वः इरा विश्वस्मै भुवनाय जायते यत् पर्जन्यः पृथिवीं रेतसा अवति। अन्वयः यत् पर्जन्यः पृथिवीं रेतसा अवति तदा वाताः प्रवान्ति विद्युतः पतयन्ति ओषधिः उत्जीहते स्वः पिन्वते इरा विश्वस्मै भुवनाय जायते। पदार्थः यत् पर्जन्यः यदा पर्जन्यो देवः पृथिवीं भूमिं रेतसा नाम उदकेन अवति नाम रक्षति पालयति वा तदा वाताः नाम वायवः मरुतो वा प्रवान्ति नाम चलन्ति विद्युतः नाम सौदामिन्यः तडितः पतयन्ति निपतन्ति नभसि दृष्टिपथम् आयान्ति। ओषधिः नाम ओषधयः वनस्पतयः वा उत एवं च जिहते जिहते नाम उद्गच्छन्ति प्रवर्धन्ते वा श्वः अंतरिक्षात् पिन्वते क्षरते अर्थात नभः जलबिन्दुन् उद्गच्छति। इराः नाम भूमिः पृथिवी विश्वस्मै सर्वस्मै भुवनाय सर्वजगद्हिताय लोकाय जायते अर्थात समर्था भवति। व्याख्या अस्मिन् मन्त्रे पर्जन्यदेवस्य कार्य व्यापारे प्राकृतिकानि दृश्यानि कानि कानि प्रादुर्भवन्ति इति विषये ऋषिः कथयति। वर्षतो यदा पर्जन्यदेवः जलवर्षेण इमां भूमिं शीतत्वं प्रापयन् जलवर्षणशीलं भवति तदा वाताः वृष्ट्यर्थं चलन्ति विद्युतस्य विद्योतन्ते पृथिव्याम् ओषधयः प्रवर्धन्ते अनेन प्रकारेण समृद्धेयं धरा समस्तजनाय कल्याणकारिणी जायते। पंचम मंत्रः यस्य व्रते पृथिवी नन्नमीति यस्य व्रते सप वज्रभृरीति यस्य व्रते ओषधिर्विश्वरूपाः स नः पर्जन्यः महिषर्मयच्छ। पदपाठः यस्य व्रते पृथिवी नन्नमीति यस्य व्रते शफवत् जर्भुरीति यस्य व्रते ओषधिः विश्वरूपाः सः नः पर्जन्य महि शर्म यच्छ। अन्वयः यस्य व्रते पृथिवी नन्नमीति यस्य व्रते शफवत् जर्भुरीति यस्य व्रते विश्वरूपः ओषधिः स पर्जन्यः नः महि शर्म यच्छ। यस्य पर्जन्यस्य व्रते कर्मणि अनुशासने वा पृथिवी नाम भूमिः धरा वा नन्नमीति अत्यधिकं नमति भूयो भूयो वा नमति सर्वेषाम् अधो भवति वा सायणः अत्यन्तम् आद्रीभूता भवति इति वेङ्कटमाधवः। यस्य व्रते महता पर्जन्यदेवस्य अनुशासने शफवत् गावः अश्वाः अन्ये जे क्षीरोजुक्ताः पशवः जर्भुरीति भ्रीयते पूर्यते गच्छति वा इति सायणः पुष्टं भवति इति वेङ्कटमाधवः। कंपते उत्प्लवते इति पाश्चात्याः परितो विचरति इति आधुनिकाः। यस्य व्रते यस्य पर्जन्यदेवस्य अनुशासने विश्वरूपाः नानारूपाः ओषधिः वनस्पतयः काले काले पृथिव्यां जायन्ते इति शेषः स एव पर्जन्यः
स पूर्वोक्त गुणविशिष्ट ये पर्जन्य नः अस्मभ्यं मही नाम महत् शर्म इत्युक्ते सुखम शरणं वा यच्छ प्रयच्छ देहि वा। व्याख्या मंत्रेस्मिन् पर्जन्यस्य कर्मणि बहूनि सुखदायक कार्याणि भवन्ति इति प्रतिपादितमस्ति। तस्मात् देवात् सुख प्राप्त्यर्थं निम्नोक्त रूपेण प्रार्थनायाः निरूपणं दृश्यते। यस्य पर्जन्यदेवस्य अनुशासने पृथिव्यपि अत्यधिकं नमति, यस्य च अनुशासने सर्वविधाः पशवः वनस्पतयश्च वर्तन्ते, तादृक् त्वं हे पर्जन्य अस्मभ्यं महत् सुखं प्रयच्छ। स्वकर्मणा नानाभोग्य पदार्थानाम् उत्पाद्य अस्मभ्यं सुखं देहि इति भावः। षष्ठ मंत्रः दिवो न वृष्टिं मरुतोरिरिध्वं प्रपिन्वत वृष्णो अश्वस्य धाराः अरवांगतेन स्तनयितृणेह्य पोनिषिचन असुरः पिता नः। पदपाठः दिवः नः वृष्टिं मरुतः ररिध्वं प्रपिन्वत वृष्णः अश्वस्य धाराः अर्वांग एतेन स्तनयितृणा आ इहि अपः निसिंचन असुरः पिता नः। अन्वयः मरुतः नः दिवः वृष्टिमिररिध्वं वृष्णः अश्वस्य धाराः पीपन्वत एतेन स्तनयितृणा अर्वांग आ इहि अपः निसिंचन असुरः नः पिता। हे मरुतः हे वायवः नः अस्मभ्यं दिवः अर्थात अंतरिक्षात् वृष्टिं वर्षा जलवृष्टिं वा ररिध्वं प्रयच्छ देहि। वृष्णः नाम वर्षणशीलः अश्वस्य व्यापकस्य मेघस्य अश्वसंबन्धिनः वा धाराः नाम जलधाराः प्रपिन्वतः प्रकृष्टरूपेण अतिशयेन वा प्रख्यरतः। तथा च हे पर्जन्य एतेन स्तनयितृणा एतेन गर्जनां कुर्वता मेघेन सह अर्वाम् अस्माकं पुरः अस्माकं समख्यम् आ इहि नाम आगच्छ। अनेन पर्जन्यधारापि लोकाभिमुखम् आगमिष्यति इति भावः। अपः नाम जलानि निसिंचन प्रयच्छन् जलैः भूमिं सन्तर्पयन् तस्याः सिंचनं कुर्वन् त्वम् असुरः प्राणदाता प्राज्ञो वा दिव्यो वा नः अर्थात अस्माकं पिता पालकः असि। व्याख्या अस्या रुचः पूर्वार्धे मरुद्देवः संबोधितः अनन्तरम् उत्तरार्धे पर्जन्यदेवः संबोधितः। हे मरुद्देवः त्वं स्ववेगेन अन्तरिक्षलोकात् वृष्टिम् आनीय अस्मभ्यं यच्छ। वर्षणशिलानां मेघानां जलधाराश्च लोके प्रकर्षणेक्षर। हे पर्जन्यदेव त्वम् एतेन गर्जनशीलेन मेघेन सह अस्मद् अभिमुखम् आगच्छ। यतो हि त्वम् एव अस्माकं जलमाध्यमेन पितृतुल्यो पालकोषि। सप्तम मंत्रः अभिक्रन्दस्तनय गर्भम् आधा उदन्वता परिदीया रथेन द्रुतिं सुकर्ष विहितं न्यञ्चं क्षमा भवन्तु द्वतो निपादाः। पदपाठः अभिक्रन्द स्तनय गर्भम् आधाः उदन्वता परिदीय रथेन द्रुतिं सुकर्ष विषितं न्यञ्चं समाः भवन्तु उद्वतः निपादाः। अन्वयः हे पर्जन्य अभिक्रन्दस्तनय गर्भम् आधाः उदन्वता रथेन परिदीय विषितं न्यञ्चं द्रुतिं सुकर्ष उद्वतः निपादाः समाः भवन्तु। पदार्थ हे पर्जन्यदेव अभिक्रन्द आक्रन्दनं कुरु स्तनय नाम गर्जनां कुरु गर्भं गर्भस्थानीयम् उदकम् ओषधीषु आधाः आधेहि अर्थात सर्वत्र ओषधीषु रसम् उपस्थापय इति भावः। उदन्वता रथेन जलपूर्णेन रथेन परिदीय परितो गच्छ विसितं मुक्तबन्धनं विशेषणसितं बद्धमिति सायनः उन्मुत्तमिति आधुनिकः न्यञ्चं नाम अधोमुखम् द्रुतिं द्रुतिरूपम् उदकधारकं मेघं वा पर्जन्याधिष्ठातृदेवत्वं शुकर्ष नाम सम्यकतया आनय येन उद्वतः उच्चस्थानं निपातः निम्नस्थानप्रदेशाच्च
समाः समानरूपाः भवन्तु विगतविषमः भवन्तु इति अर्थः। अत्र ऋषिः अस्मिन् मन्त्रे पर्जन्यं प्रार्थयति यत् सः पर्जन्यदेवः वृष्टिपूर्णं जलपात्रं तथा मोचयतु यथा सर्वत्र ऊर्ध्वप्रदेशाः निम्नप्रदेशाश्च समाना भवन्तु। हे पर्जन्यदेव, त्वं भूमिम् अभिलक्ष्य गर्जनां कुरु, वर्षण संकेत शब्दं चापि सर्वजन आश्वासनाय ब्रूहि, सर्वेषु पादपेषु रसाधान रूपं गर्भम् उपस्थापय, जलवता रथेन परितो हि परिभ्रम, विमुक्त बंधनं तीर्जक वा अधमुखं वा जलावृतं मेघं पृथिव्यां सुखेन आनय, जेन क्वचित् शुष्क क्षेत्रं क्वचित् आर्द्र क्षेत्रं निम्नोन्नत प्रदेशो वा कृषि क्षेत्रं समान रूपेण जलं प्राप्नुयात्। अर्थात जलवर्षण वेगेन उन्नत प्रदेशात् मृत्तिकाक्षरण माध्यमेन विषमापि भूमिः समा भवेत् इति अर्थः। अष्टम मंत्रः महान्तं कोशमुदचा निषिञ्च स्यन्दतां कुल्या विशितः पुरस्तात्, घृतेन द्यावा पृथिवी विन्धि सुप्रपाणं भवन्तस्त्वग्न्याभ्यः। पदपाठः महान्तं कोशम उत अच नि सिंच स्यन्दतां कुल्याः विशिताः पुरस्तात्, घृतेन द्यावा पृथिवी इति वि उन्धि सुप्रपानं भवतु अग्न्याभ्यः। अन्वयः महान्तं कोशम उदच निषिञ्च कुल्यः विशितः पुरस्तात् स्यन्दतां घृतेन द्यावा पृथिवी वि उन्धि अग्न्याभ्यः सुप्रपानं भवतु। पदार्थः हे पर्जन्य, महान्तं नाम प्रवृद्धं, कोशम कोशस्थानीयं मेघं, उदच उद्गमय, निषिञ्च निम्नाभिमुखं पृथिव्याभिमुखं गमय, कुल्याः जलधाराः नद्यो वा तव जलैः समृद्धा भवन्त्यः, विशिताः विगतबन्धनाः सत्य, पुरस्तात् समक्षम् अग्रे वा स्यन्दतां प्रवहन्तु, द्यावा पृथिवीं दिवं च पृथिवीं च घृतेन क्षरणशीलेन जलेन वि विशेषेण उन्धि क्लेदय विविध प्रकारेण आर्द्रां पृथिवीं कोमलां च मृत्तिकाम् उत्पादयति इति भावः। येन अग्नाभ्यः नाम गोभ्यः सुप्रपाणं शोभनं प्रापणम् अथवा शोभनो जलाशयो यस्मिन् तथाभूतं स्थानं भवतु नाम जायताम्। अस्यां रुचि पर्जन्यः स्तूयते यत् तस्य कार्येण सर्वत्र नद्यः प्रवहन्तु, सर्वत्र गवां कृते जलानि सुलभानि भवन्तु। हे पर्जन्यदेव, त्वं महान्तं जलकोशं मेघम् उन्नतं विधाय तच्च पुनः निम्नाभिमुखं कुरु, येन सर्वत्र समानरूपेण कृषकाणां कृषिकार्यार्थं कृषिक्षेत्रं सेचनं जायेत। तव जलवर्षाणि आधिक्येन नद्यः पूर्णतां प्राप्य सर्वत्रैवाभिमुखं प्रवहन्तु। त्वं स्वजलधाराभिः द्विलोकम् आकाशं च समानरूपेण पूरयित्वा सर्वं सांसारिकक्षेत्रं विविधरूपेण आर्द्रां कुरु, येन सर्वत्र गावः पानार्थं जलं लभन्ताम्। नवममन्त्रः यत् पर्जन्यः कनिक्रदत् स्तनयन् हंसितुष्कृतः प्रतीदं विश्वमोदते यत्किञ्च पृथिव्यामधि। अत्र पदपाठः यत् पर्जन्य कनिक्रदत् स्तनयन् हंसि दुष्कृतः प्रति इदं विश्वं मोदते यत् किं च पृथिव्याम् अधि। अन्वयः हे पर्जन्य, यत् कनिक्रदत् स्तनयन् दुष्कृतः हंसि तदा इदं विश्वं यत्किञ्च पृथिव्याम् अधि विद्यते तत्सर्वं प्रतिमोद्यते। पदार्थः हे पर्जन्यः, यत् यदा कनिक्रदत् उच्चैः शब्दायमानः सन् स्तनयन् गर्जनां कुर्वन् त्वं दुष्कृतः पापकृतः हंसि विदारयसि नाशयसि, तदा इदं विश्वम् इदं समस्तं जगत् यत्किञ्च यत्किमपि दृश्यमानं पृथिव्यां नाम भूमौ अधिष्ठितं तत्सर्वं
प्रतिमोदते नाम हृष्यति। तो व्याख्या अस्मिन् मंत्रे ऋषिः कथयति पर्जन्यस्य दुष्टसंहार कर्मणा गर्जनपूर्वकं वृष्टिकार्येण च सर्वं जगत प्रसन्नतां प्राप्नोति। अत्र पर्जन्यदेवं प्रार्थयित्वा वदति हे पर्जन्यदेव यदा वर्षा ऋतुः त्वम् उच्चैः शब्दैः गर्जनां कुर्वन् सर्वान् जलावरोध भूतान् दुष्टान् दुष्कर्माणः नाशयसि तदैव तव जलमवाप्य जगतः सर्वे जीवाः जन्तवः पादपाश्च मोदन्ते। वृष्टेः सर्वजगत प्रीतिकारणत्वं प्रसिद्धम् इति सायणः। दशम मंत्रः अवर्षिर्वर्ष मृदुषु घृभायाकर्धन्वा न्यते तवाउ अजीजन ओषधिर्भोजनाय कमूत प्रजाभ्यो विदो मनीषा। पदपाठः अर्वशिः वर्षम् उत उ इति शु घृभाय अकः धन्वानि अति एवति उ इति अजिजनः ओषधिः भोजनाय कम उत प्रजाभ्यः अविदः मनीषाम्। अन्वयः हे पर्जन्य वर्षम् अवर्षिः उत उषु गृभाय धन्वानि अति एतवै उ अकः भोजनाय ओषधिः कम अजिजनः उत प्रजाभ्यः मनीषाम् अविदः। पदार्थः हे पर्जन्य वर्षं नाम वर्षण जलम अवर्षिः वृष्टवान् असिः उत इदानीम् उ निश्चितरूपेण सुगृभाय स्वजलवृष्टिं सम्यक्तया गृहाण परिहर इत्यर्थः। धन्वानि शुष्कप्रायः स्थलानि क्षेत्राणि मरुस्थलानि वा अति एतवै उ पारं गन्तुं योग्यानि जलपूर्णानि अर्थात जानि स्थलानि जलरहितानि पूर्वम् आसन् तानि परिमित जलपूर्णानि नत्व अगाध जलमितानि निमज्जितानि इत्यर्थः। अकः नाम कृतवानसि तथा च भोजनाय मानवानाम् अन्नलाभाय भोगाय वा ओषधिः वनस्पतिः ऊकम् इत्यतो पादपूरणो निपातौ अजिजनः उत्पादितवानसि जलवर्षणेन उत अपि च प्रजाभ्यः जनेभ्यः जजमानेभ्यः भक्तेभ्यो वा मनीषां स्तुतिं च अविदः प्राप्तवान् आसि। व्याख्या सायणमतानुसारम् इयम् अतिवृष्टि विमोचनी रूक अस्ति। जलवृष्टि अनन्तरं संतोष भावं प्रकटयन् ऋषिः कथयति हे पर्जन्यदेव इदानीं त्वं जलवृष्टिं विधाय पूरितधर्मासि यतहि त्वं मरुस्थलानि जलैः आप्लुतानि तथापि पारं गन्तुम् अर्हाणि कृतवान् असि तदर्थं च यजमानानां स्तुतिमपि प्राप्तवान् असि तस्मात् स्वकीयां जलवृष्टिं शीघ्रं परिहर इति भावः। अतः निष्कर्षरूपेण वक्तुं शक्यते अयं मेघस्य अभिमानिनी देवते इति मन्यते। देवता जः स एव देवः। अत्र पर्जन्यदेवः अस्माकं कृते धनं सुखं प्रयच्छतु अस्माकं कृते वृष्टिमानयतु। एषः देवः अन्तरिक्षलोकस्य देवः वर्तते। लोकत्रयमस्ति पृथ्वीलोकः अन्तरिक्षलोकः द्युलोकस्यति। पृथ्वीलोकस्य देवः अग्निदेवः अन्तरिक्षलोकस्य देवः इन्द्रो वा वायुः मरुतो वा पर्जन्यो वा। द्युलोकस्य देवः आदित्यः अन्तरिक्षलोकस्य देवः पर्जन्यदेवः। तस्य मुख्यकर्म अस्ति वृष्टिकर्म। वृष्टिकर्मणा पृथिवी सस्यशालिनं भवति। पर्जन्येन तत्र सस्यानि जायन्ते मानवाः जीवाः उपकृताः भवन्ति। परन्तु अत्र अनेन मन्त्रेण ज्ञायते वृष्टि न्यूना न भवेत् अत्यधिकमपि न भवेत्। यदि अत्यधिकं वृष्टिः भवति चेत् तर्हि हानिकारकं भवति न्यूना भवति वा चेत् तर्हि हानिकारकं भवति। तदर्थम् अत्र ऋषिः प्रार्थयति हे पर्जन्यदेव त्वम् एतावत् वृष्टि कुरु येन अस्माकं कृते गोभ्यः कृते जीवानां कृते मानवानां कृते पर्याप्तरूपेण आवश्यकतायाः पूर्णं स्यात्। इतोपि अधिकं न भवेत्। अपि च अत्यधिकजलवर्षेण विषमा भूमि समानी करोतु। अर्थात् विषमा भूमि यथा निम्नप्रदेशः भूमि तत्र समाना भवेयुः तद्वत् एव वृष्टिः भवेत् चेत् समीचीनमिति तत्र ऋषिः प्रार्थयति।
पर्जन्यदेवं प्रार्थयित्वा पुनः ऋषिः कथयति, हे पर्जन्यदेवः, त्वम् अस्माकं कृते महत् सुखकारकमेव, यतोहि भवतः आगमनेन तत्र जीवाः, मानवाः, पादपाः, वृक्षाः सर्वे एव तत्र तुष्यन्ति, प्रमुदिताः भवन्ति, आनन्दिताः भवन्ति। भवतः जलवर्षणेन किं पादपेषु वनस्पतिषु गर्भं नाम जलरूपं बिन्दुमाध्यमेन तत्र किं भवति, गर्भस्य उदरं भवति, अर्थात् गर्भसन्तानं जायते, येन पादपाः प्रवर्धिताः भवन्ति। अतः अनेन स्पष्टं भवति पर्जन्यदेवः अस्माकं सर्वेषां कृते एव महत् श्रेयकरः मान्यः। तत्र तस्य देवस्य गुणगानं कुर्वन् ऋषिः तं प्रार्थयति। किमर्थम् इत्युक्ते यः अस्माकं कृते किमपि प्रयच्छति स एव देवः। अत्रापि पर्जन्यदेवः वृष्टिं दत्त्वा अस्माकं महत् उपकारं करोति। एतदर्थं तस्य देवस्य गुणगानम् अस्मिन् सूक्ते एव श्रूयते। नमो नमः।